अथ पञ्चमं दशकम् अव्यक्तमिदन्न किञ्चिदभवत् प्राक् प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायाल्लयम् नो मृत्युश्च तदामृतं च समभून्नाह्नो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यथ किल परानन्दप्रकाशात्मना कालः कर्म गुणाश्च जीवनिवः विश्वं च कार्यं विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः तेषान्नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठता नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत्सम्भवः एवं च द्विपरार्धकालविगता वीक्षांसि सृक्षात्मिका बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयं मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्याः सहायक्रियाम् मायासन्निहितोऽप्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता सञ्चोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजद्योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधान स्वयं जीवेऽस्मिन् खलु विकल्पमहमित्युद्बोधनिष्पादकः चक्रेऽस्मिन् स विकल्पबोधकमहं तत्त्वं महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमोति बहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात्त्रिविधतामासाद्य वैकारिकः भूयस्तैजसतामसाभिति भवन्नाद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशावातार्कपाश्यश्विनः वह्नीन्द्राच्युतमित्रकान् विधुविधि श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्यन्वितं तच्चान्तःकरणं विभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणस्तत्तामसांशात् पुनः तन्मा मात्रन्नभसोमरुत्पुरपते शब्दो जनित्वद्बलात् शब्दाद्व्योम ततः ससर्जिथ विभो स्पर्शं ततो मारुतं तस्माद्रूपमतो महोऽथ च रसन्तोऽयं च गन्धं मही एवं माधव पूर्वपूर्वकलनादाद्याद्यधर्मान्वितम् भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्तथेन्द्रियगणा देवाश्च जाताः पृथक् नोषे कुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा त्वन्नानाविधसूक्तिभिर्नुतगुणस्तत्त्वान्यमून्याभिषन् चेष्टाशक्तिमुदीर्यतानि घटयन्हैरण्यमण्डं व्यथाः अण्डं तत् खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाः
నిర్భిందన్నకృతాశ్చతుర్దశ జగద్రూపం విరాడాహ్వయం సాహస్రైః కరపాదమూర్ధని బహైర్నిశేష జీవాత్మకః నిర్భాధిపాయస్వ సర్వామయా నారాయణీయే విరాట్ పురుషోత్పత్తి వర్ణనం నామ పంచమం దశకం సమాప్తం నారాయణాఖిల గురో భగవన్ నమస్తే.